अथ श्रीमन्नारायणीयं षड्विंशतितमं दशकं गजेन्द्रमोक्षवर्णनम्। इन्द्रद्युम्नः पाण्ड्यखण्डाधिराजः त्वद्भक्तात्मा चन्दनात्रौ कदाचित् त्वत्सेवायामग्नधीरालुलोके नैवागस्त्यं प्राप्तमातिथ्यकामम्। कुम्भोधूतिः सम्पृतः प्रोतभारः स्तब्धात्मा त्वं कस्ति भूयं भजेति। शप्त्वाथैनं प्रत्यकात्सोऽपि लेभे अस्तीन्द्रत्वं त्वत्स्मृतिव्यक्तिधन्यम्। दुग्धाम्बोधे मध्यभाजित्रिकूटे क्रीटन् शैले यूथपो यौवशाभिः सर्वान् जन्तूनत्यवर्तिष्ठशक्त्या त्वद्भक्तानां पुत्रनोत्कर्षलाभः स्वेन स्थेम्ना दिव्यदेशत्वशक्त्या सोऽयं खेता न प्रजानन् कदाचित् शैलप्रान्ते घर्मतान्तः सरस्यां यूथैः साधन् त्वत्प्रणुनोभिरेमे कूकुस्तावद्देवलस्यापि शापात् ग्राहीभूतस्तच्चले वर्तमानः जग्राहैनं हस्तिनं पाददेशे शान्त्यर्थं हि श्रान्तितोऽसि स्वकानां त्वत्सेवाया वैभवादुर्निरोधं युध्यन्धन् तत्त्वत्सराणां सहस्रं प्राप्ते काले त्वत्पदैकाख्यसिद्धये न प्राप्रान्तं हस्तिवर्यौ व्यधास्त्वम् आर्त्यो व्यक्तप्राक्तनज्ञानभक्तिः क्षुण्डोक्षिप्तैः पुण्डरीकैः समर्चन् पूर्वाभ्यस्तन्निर्विशेषात्मनिष्ठं स्तोत्रं श्रेष्ठं सोन्वकातीत् परात्मन् श्रुत्वा स्तोत्रं निर्गुणस्थं समस्तं ब्रह्मेशात्यैनाहमित्यप्रयाते सर्वात्मा त्वं भूरि कारुण्यवेगात् दाक्ष्यारूढः प्रेक्षितो भूः पुरस्तात् अस्तीन्द्रन्तं हस्तपद्मेन धृत्वा चक्रेण त्वन्नक्रवर्यौ व्यधारीः गन्धर्वेऽस्मिन् मुक्तशापे सहस्ति त्वत्सारूप्यं प्राप्य देदीप्यते स्म एतद्वृत्तं त्वाञ्च माञ्च प्रगेयक गायेत् सोऽयं भूयसे श्रेयसे स्यात् इत्युक्त्वैनन्तेन सार्धं कतस्त्वं कृष्ण्यौ विष्णो पाति वातालयेश इति श्रीमन्नारायणीये गजेन्द्र मोक्ष वर्णनं नाम षड्विंशतितमं दशकं समाप्तं। नारायणाखिल गुरो भगवन् नमस्ते नारायणाखिल गुरो भगवन् नमस्ते। अथ श्रीमन्नारायणीयं सप्तविंशतितमं दशकं क्षीराब्धिमथने कूर्मावतारवर्णनम्। दुर्वासासुरवनिताप्तदिव्यमाल्यं शक्राय स्वयमुपदाय तत्र भूयः नागेन्द्रप्रतिमृतिते शशापशक्रं काक्षान्तिस्त्वदितरते बतांशजानां शापेन प्रतितजरेथ निर्जरेन्द्रे देवेष्वप्यसुरजितेषु निष्प्रभेषु शर्वात्याः कमलजमेत सर्वदेवाः निर्वाणप्रभव समं भवन्तमापुः ब्रह्मात्यै स्तुतमहिमा चिरन्तदानीं प्रादुष्यन् वरदपुरः परेण धाम्ना हे देवादितिचकुलैर्विधाय सन्धिं पीयूषं परिमथतेति पर्यशास्त्वं सन्धानन् कृतवती तानवै सुरौघे मन्धानन्नयति मतेन मन्दराद्रिं भ्रष्टेऽस्मिन् पदरमिवोद्वहन् खखेन्द्रे सत्यस्तौ विनिहितवान् पयः पयोधौ आधाय कृतमथवा सुखिं परत्रां पार्थोधौ विनिहित सर्वबीजजाले प्रारब्धे मथन विधौ सुरासुरैस्तैः व्याजात्वं भुजगमुखे करोऽसुरारीन् क्षुब्धाद्रौ क्षुभितल जलोधरे तदानीं दुग्धाब्धौ गुरुतर भारतो निमग्ने देवेषु व्यधिततमेषु तत्प्रियैषि
प्राणैषिकमठतनुं कठोरपृष्ठाम् वज्राद्यस्थिरतरकर्परेण विष्णो विस्तारात् परिकतलक्षयोजनेन आम्भोधे घुबरगतेन वर्ष्मणा त्वं निर्मग्नं क्षितिधरनाथ मुन्निनेथ उन्मग्ने झटिति ददाधराधरेन्द्रे निर्मेष्ठुर्दृढमिक सम्मतेन सर्वे आविश्य द्वितयकनेऽपि सर्पराजे वैवश्यं परिशमयन्यविवृतस्तान् उद्दामभ्रमणजवो न मत्किरीन्द्रञ्जस्तैकस्थिरतर हस्तपङ्कजं त्वाम् अभ्रान्ते विधिगिरिशादय प्रमोदात् उद्भ्रान्तानुनुवुरुपात पुष्पवर्षाः दैत्यौघे भुजगमुखानिलेन तप्ते तेनैव त्रिदशकुलेऽपि किञ्चिताते कारुण्यातव किल देववारिवाहाः प्रावर्षन्नमरगणान् दैत्यसङ्घान् उद्भ्राम्यद्बहुतिमिनक्रचक्रवाले तत्राब्धौ चिरमथितेऽपि निर्विकारे येगस्त्वं करयुगकृष्णसर्पराजः सम्राजन् पवनपुरेश पाहि रोगात् इति श्रीमन्नारायणीये क्षीराब्धिमथने कूर्मावतार वर्णनं नाम सप्तविंशतितमं दशकं समाप्तं। नारायणाखिल गुरो भगवन्नमस्ते, नारायणाखिल गुरो भगवन्नमस्ते। अथ श्रीमन्नारायणीयम् अष्टाविंशतितमं दशकम् अमृतमथने कालकूटात् उत्पत्तिवर्णनं लक्ष्मी स्वयंवर वर्णनम् अमृतोत्पत्तिवर्णनं च तरलं तरलानलं पुरस्तात् जलतेरुक्विजगालकालकूटम् अमरस्तुतिवादमोदनिघ्नः गिरिशस्तन्निपपौ भवत्प्रियार्थम् विमथत्सु सुरासुरेषु जाता सुरभिस्तामृषिशून्यधास्तृधामन् अयरत्नमभूदथे परत्नम् द्युतरुश्चाप्सरसः सुरेषु तानि जगदीश भवत्परा तदानीं कमनीया कमला बभूव देवी अमलामवलोक्य यां विलोलक सकलोऽपि स्पृहयां बभूव लोकः त्वयि तत्तकृते तदैव देव्यै त्रिदशेन्द्रो मणिपीठिकाव्यतारीत् सकलोपकृताभिषेचनीयैः ऋषयस्तां श्रुतिगीर्भिरभ्यषिञ्चन् अभिषेकजलानुपादिमुक्तत्वदपाङ्गैरवभूषिताङ्गवल्लीं मणिकुण्डलपीतचेलहारप्रमुखैस्तामराधयोन्वभूषन् वर्णस्रजमातभृङ्गनादां ददती सा कुचकुम्भमन्दयाना पदसिञ्चितमञ्जुनूपुरा त्वां फलितौ व्रीलविलाससादमाद गिरिशत्रुकिनादि सर्वदेवान् गुणभाजोऽप्यविमुक्तदोषलेशान् अवमृश्य सदैव सर्वरम्ये निहिता त्वय्यनयापि दिव्यमाला पुरसा तरसा ममानिथैनां भुवनानां जननीमनन्यभावां वधुरो विलसत्तदीक्षणश्री परिवृष्ट्या परिपुष्टमास विश्वम् अतिमोहन विभ्रमा तदानीं मदयन्ती खलु वारुणी निरागात् तमसः पदवीमतास्त्वमेनाम् अतिसम्माननया महासुरेभ्यः तरुणाम्बुधसुन्दरस्तदा त्वं ननु धन्वन्तरिरुत्थितों पुराशेः अमृतं कलशे वहन्तराभ्याम् अखिलार्धिं हरमारुतालये च इति श्रीमन्नारायणीय अमृतमथने कालकूटात् उत्पत्तिवर्णनं लक्ष्मी स्वयंवर वर्णनम् अमृतोत्पत्तिवर्णनं चेति अष्टाविंशतितमं दशकं समाप्तं। नारायणाखिल गुरो भगवन्नमस्ते, नारायणाखिल गुरो भगवन्नमस्ते। अथ श्रीमन्नारायणीयम् एकोनविंशतितमं दशकम् एकोनत्रिंशत्तमं दशकं समाप्तं।
देवानाम् अमृतोपलब्धि प्रकार वर्णनम् उद्गज्जतस्तव करादमृतं हरत्सु दैत्येषु तान शरणाननुनीय देवान् सत्यस्तिरोदधित देव भवत्प्रभावात् उद्यत्स्वयूथ्यकलहादिति च बभूवुः श्यामामृचापि वयसापि तनुं तदानीं प्राप्तोऽसि तुङ्गकुचमण्डलभङ्गुरान्त्वं पीयूषकुम्भकलहं परिमुच्य सर्वे तृष्णाकुला प्रतिययुस्त्वतुरोजकुम्भे का त्वं मृगाक्षिभिर्विभजस्व सुधामिमामित्यारूढरागविवशा नभियाचतो मून् विश्वस्य ते मयि कथं कुलटास्मि दैत्याः इत्यालपन्नपि सुविश्वसितानतानीति मोदा सुधा कलशमेषु ततत्सु सात्वं दुश्चेष्टितं मम सषड्वमिति ब्रुवाना पङ्क्तिप्रभेदविनिवेशितदेव दैत्याः लीलाविलासगतिभिः समधा सुधान्ताम् अस्मास्वियं प्रणयिनीत्य सुरेषु तेषु जोषं स्थितेष्वथ समाप्य सुधां सुरेषु त्वं भक्तलोकवशगो निजरूपमेत्य स्वर्भानुमर्थपरिपीतसुधौ व्यलावीः त्वत्तः सुधाहरणयोग्यफलं परेषु दत्त्वा गते त्वयि सुरैः खलु ते व्यगृह्णन् घोरेऽर्थमूर्च्छदिरने बलिदैत्यमायाव्य मोहिते सुरगणे त्वमिकाभिरासीः त्वं कालनेमिमथमालि मुखान् च घन्त शक्रो जगान बलिजं भवलान् सपाकान् शुष्कार्द्रदुष्करवधेन मुचौचलूने फेनेन नारदकिराञ्जरुणोरनन्त्वं योषावपोर्धनुजमोहनमाकितन्ते श्रुत्वा विलोकनकुतूहलवान् महेशः भूतैः समं गिरिजया च कतः पतन्ते स्तुत्वा ब्रवीद्नभिमदन् त्वमथोतिरोधाः आरामसीमनि च कन्दुकखातलीलालोलायमान नयनाकमनीमनोज्ञां त्वामेष वीक्ष्य विकलस्वसना मनोभुः वेदाननङ्गरिपुरङ्गसमालिलिङ्ग भूयोऽपि विकृतवती मुखधाव्य देवः वीर्यप्रमोक्ष विकसत् परमार्थबोधः त्वन्मानितस्तव महत्त्वमुवाच देवे तत्तादृशस्त्वमभवात् निकेतनाथ इति श्रीमन्नारायणीय देवानाम् अमृतोपलब्धिप्रकारवर्णनं नाम एकोनत्रिंशत्तमं दशकं समाप्तं। नारायणाखिल गुरो भगवन्नमस्ते, नारायणाखिल गुरो भगवन्नमस्ते। अथ श्रीमन्नारायणीयं त्रिंशत्तमं दशकं वामनावतारवर्णनं शक्रेण संयति हतोऽपि बलिर्महात्मा शुक्रेण जीविततनुः क्रतुवर्धितोष्मा विक्रान्तिमान् भयनिलीनसुरान् त्रिलोकीं चक्रे वशे सव तव चक्रमुखादभीतः पुत्रार्तिदर्शनवशाददितिर्विषण्णा टङ्काशपन्निजपतिं शरणं प्रपन्ना त्वत्पूजनं तदुदितं किपयोव्रताख्यं सा द्वादशाकमचरत् त्वयि भक्तिपूर्णा तस्यावधौ त्वयि निलीनमतेरमुष्याः श्यामश्चतुर्भुः स्वयमाविरासीः नम्राञ्चतामिह भवत्तनयो भवेयं गोप्यम् अदीक्षणमिति प्रलपन्नयासीः त्वं काश्यपे तपसि सन्निधत्तदानीं प्राप्तोऽसि गर्भमदिते प्रणुतो विधात्रा प्रासूत च प्रकटवैष्णव दिव्यरूपं सा द्वादशी श्रवणपुण्यदिने भवन्तम्
पुण्याशमन्तमभिवर्षति पुष्पवर्षैः हर्षाकुले सुरकुले कृततूर्यघोषे वध्वाञ्जलिं जय जयेति नुतः पितृभ्याम् त्वन्तक्षणे पटुतमौ वटुरूपमाधाः तावत् प्रजापतिमुखैरुपनीयमौञ्जीदण्डाजिनाक्ष वलयादिभिरर्च्यमानः ते दीप्यमानवपुरीशकृताग्निकार्यक त्वं प्रास्थिता बलिगृहं प्रकृताश्वमेधम् गात्रेण भाविमहिमोचितगौरवं प्राक् व्यावृण्वतेव धरणी चलयन्नयासीः छत्रं परोष्मदिरनार्थमिवादधानः दण्डं च दानवचने विवसन्निधातुं तानर्मतोत्तरतटे हयमेधशालाम् आसे तुषित्वयि रुचा तव रुद्धनेत्रैः भास्वान् किमेष दहनोऽनुसनत्कुमारः योगीनुकोऽयमिति शुक्रमुखैः शशङ्के आनीतमाशु भृगुभिर्मकसाभिभूतैः त्वां रम्य रूपमसुरः पुलकावृताङ्गः भक्त्या समेत सुकृती परिनिच्य पादौ तत्तोऽयमन्वधृतमूर्धनितीर्थतीर्थम् प्रह्लादवंशजतया कृतभेद्विजेषु विश्वासतोऽनुतदितं दिदितोऽपि लेभे यत्ते पदाम्बुगिरिशस्य शिरोभिलाल्यं सत्त्वो विभो गुरुपुरालय पालयेथाः इति श्रीमन्नारायणीये वामनावतारवर्णनं नाम 30तमं दशकं समाप्तं। नारायणाखिल गुरो भगवन्नमस्ते। नारायणाखिल गुरो भगवन्नमस्ते। अथ श्रीमन्नारायणीयम् 31तमं दशकं बलितर्पहरणवर्णनम्। प्रीत्या दैत्यस्तव तनुमः प्रेक्षणात् सर्वथापि त्वामाराध्यन्नचितरचयन्नञ्जलिं सञ्जगाद मत्तः किन्ते समभिलषितौ विप्रसूनो वद त्वं वित्तं भक्तं भवनमवने वापि सर्वं प्रदास्ये कामक्षीणां बलिकिरमुपाकर्ण्य कारुण्यपूर्णोऽप्यस्योत्सेकं शमयितुमना दैत्यवंशं प्रशंसन् भूमिं पादत्रयपरिमितां परार्थयापमासि तत्त्वं सर्वं देहीतु निगदिते कस्य हास्यन्न वा स्यात् विश्वेशं मान्त्रिपतमिह कियाचसे बालिशस्त्वं सर्वां भूमिं वृणुकिमपुनेत्रालपत्वांशदृप्यन् यस्मादर्पात्रिपतपरिभूत्य क्षमः क्षेपवादान् बन्धं चासावगमदतर्कोऽपि काढोपशान्त्यै पादत्रय्या यदि न मुदितो विष्टपैर्नापि तुष्येत् एतोक्तेऽस्मिन् वरद भवते दातुः मे ततोऽयम् दैत्याचार्यस्तव खलु परीक्षार्थिनः प्रेरणातं मामादेयं हरिरयमितो व्यक्तमेवाबभाषे याचत्ये वै यदि स भगवान् पूर्णकामोऽस्मि सोऽहं दास्याम्येव स्थिरमिति वदन् काव्यशब्दोऽपि दैत्यः विन्ध्यावल्या निजदयितया तत्तपात्याय तुभ्यं चित्रं चित्रं सकलमपि सप्रार्पयत्तोयपूर्वं निस्सन्देहन्दिति कुलपदौ त्वय्यशेषार्पणं तत् व्यातन्वाने मुमुचुरुषयः सामराः पुष्पवर्षम् दिव्यं रूपं तव च ददितं पश्यतौ विश्वभाजाम् उच्चैरुच्चैरवृतदवधीकृत्य विश्वाण्डभाण्डम् त्वत्पादाक्रन्निजपदकतं पुण्डरीकोद्भवोऽसौ कुण्ठितो यैरसि च तपुनात्यज्जलौ विश्वलोकान् हर्षोत्कर्षात् सुबहुननुते खेचरैरुत्सवेऽस्मिन्
भेरिन्निघ्नन् भुवनमचरज्जाम्बवान् भक्तिशाली तावद्दैत्यास्त्वनुमतिमृते बन्धुरारब्धयुद्धाः देवोपेदै भवदनुचैरसङ्गता भङ्गमापन् कालात्मायौ वसति पुरतो यद्वशात् प्राग्जिता स्मः किं वो युद्धैरिति बलिकिरातेऽथ पातालमापुः पाशैर्बद्धं पदकपतिना दैत्यमुच्चैरवादीः तातीगन्दिश मम पदं किन्न विश्वेश्वरोऽसि पादं मूर्ति प्रणय भगवन् नित्यकम्पौ वदन्तम् प्रह्लादस्तं स्वयमुपगतो मानयन्नस्त्ववीत्वाम् दर्पोचित्यै विहितमखिलं दैत्यसिद्धोऽसि पुण्यैः लोकस्तेस्तु त्रिदिव विजयी वासवत्वं च पश्चात् मत्स्यासायुज्यं भजत पुनरित्यन्वगृह्णा बलिं तं विप्रैः सन्दानितमखबरः पाहि वातालयेश इति श्रीमन्नारायणीये बलिदर्पहरणवर्णनं नाम एकत्रिंशत्तमं दशकं समाप्तं। नारायणाखिल गुरो भगवन्नमस्ते, नारायणाखिल गुरो भगवन्नमस्ते। अथ श्रीमन्नारायणीयं द्वात्रिंशत्तमं दशकं मत्स्यावतारवर्णनं पुरा हयग्रीवमहासुरेण षष्ठान्तरान्तोऽत्यतकाण्डकल्पे निद्रोन्मुखब्रह्ममुखाधृतेषु वेदेष्वदित्सः किल मत्स्यरूपम् सत्यो व्रतस्य द्रमिलाधिभर्तुः नदीजले तर्पयतस्तदानीं कराञ्जलौ सञ्ज्वलिताकृतिस्त्वम् अदृश्यतः कश्चन बालमीनः क्षिप्तञ्जले त्वाञ्चकितौ विलोक्य निन्येऽम्बुपात्रेण मुनिस्वगेहम् स्वल्पैरहोभिः कलशीं च कूपं वापीं सरश्चानशिषे विभो त्वं योगप्रभावात् भवदाज्ञयैव नीतस्ततस्त्वं मुनिना पयोधिं पृष्टो मुना कल्पदिदृक्षुमेनं सप्ताहमास्वेति वतन्नयासीः प्राप्ते त्वदुक्ते हनिवारिधारा परिप्लुते भूमितले मुनीन्द्रः सप्तर्षिभिः सार्धमपारवारिन् युद्धूर्णमानः शरणय्ययौ त्वां धरान्त्वदादेशकरीमवाप्तां नौरूपिणीमारुरुहुस्तदा ते तत्कम्पकम्प्रेषु च तेषु भूयः त्वमम्बुधेराविरभूर्महीयान् झषाकृति योजनलक्षदीर्घां दधानमुच्चैस्तरतेजसन्त्वां निरीक्ष्य तुष्टा मुनयस्त्वदुक्त्या त्वतुङ्गशृङ्गेतरनिम्बबन्धुः आकृष्टनौको मुनिमण्डलाय प्रदर्शयन् विश्वजगद्विभागान् संस्तूयमानो नृवरेण तेन ज्ञानं परञ्चोपदिशन्नचारीः कल्पावधौ सप्तमुनीन् पुरोवत् प्रस्थाप्य सत्यौ व्रतभूमिपन्तं वैवस्वताख्यं मनुमादधानः क्रोधाधयग्रीवमभिद्रुतो भूः स्वतुङ्गशृङ्गक्षतवक्षसन्तं निपात्य दैत्यन् निगमान् गृहीत्वा विरिञ्चये प्रीतकृते तदा नः प्रभञ्जनागारपते प्रपायाः इति श्रीमन्नारायणीये मत्स्यावतारवर्णन नाम द्वात्रिंशत्तमं दशकं समाप्तं। नारायणाखिल गुरो भगवन्नमस्ते, नारायणाखिल गुरो भगवन्नमस्ते।